नमः। ఓం హం హనుమతే నమః. శ్రీ పంచముఖ హనుమత్ కవచం. అస్య శ్రీ పంచముఖ హనుమన్మంత్రస్య బ్రహ్మా ఋషిః గాయత్రీ ఛందః పంచముఖ విరాట్ హనుమాన్ దేవతా హ్రీం బీజం శ్రీం శక్తిః క్రౌం కీలకం క్రూం కవచం క్రైం అస్త్రాయ ఫట్ इति दिग्बन्धः. श्री गरुड उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वन्तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकराळवदनं भ्रुकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनं पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलम् सर्वनागप्रशमनं विषभूतादिकुरुन्तनम् उत्तरं साकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघानशरणं तत्स्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुम् भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहं प्रेतासनोपविष्टन्तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखम् पञ्चास्यमच्युतमनेकविचित्रवर्ण वक्त्रं शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकुटैरुपशोभिताङ्गं पिङ्गाक्षमाज्यमुनिशं मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहरं परं शत्रुं संहार मां रक्ष श्रीमन्नापदमुद्धर हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता ॐ हरिमर्कटमर्कटाय स्वाहा ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय कराळवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशङ्कराय स्वाहा ॐ अस्य श्री पंचमुख हनुमन्मन्त्रस्य
శ్రీరామచంద్ర ఋషి అనుష్టుప్ ఛంద పంచముఖవీర హనుమాన్ దేవత హనుమాన్ ఇది బీజం వాయుపుత్ర ఇది శక్తి అంజనీసుత ఇది కీలకం శ్రీరామదూత హనుమత్ప్రసాద సిద్ధ్యర్థే జపే వినియోగః ఇతి ఋష్యాదికం విన్యసేత్ అధకరన్యాసః ఓం అంజనీసుతాయ అంగుష్టాభ్యాం నమః ఓం రుద్రమూర్తయే తర్జనీభ్యాం నమః ఓం వాయుపుత్రాయ మధ్యమాభ్యాం నమః ఓం అగ్నిగర్భాయ అనామికాభ్యాం నమః ఓం రామదూతాయ కనిష్ఠికాభ్యాం నమః ఓం పంచముఖ హనుమతే करतलकरपृष्ठाभ्यां नमः अथ अंगन्यासः ओम अंजनीसुताय हृदयाय नमः ओम रुद्रमूर्तये शिरसे स्वाहा ओम वायुपुत्राय शिखायै षट् ओम अग्निगर्भाय कवचाय हुं ओम रामदूताय नेत्रत्रयाय वौषट् ओम पंचमुख हनुमते अस्त्राय फट् पंचमुख हनुमते स्वाहा इति दिग्बन्धः अध ध्यानं वन्दे वानरनारसिंह खगराट् क्रोडाश्व वक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिंहलं खट्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहम् अध मन्त्रम् ॐ श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीतादुःखनिवारणाय लङ्कादहनकारणाय महाबलप्रचण्डाय फाल्गुणसखाय कोलाहल सकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रनिर्लङ्घनाय पिङ्गळनयनाय अमितविक्रमाय सूर्यबिम्बफलसेवनाय दुष्टनिवारणाय दृष्टिनिरालङ्कृताय संजीविनी संजीवितांगद लक्ष्मण महाकविसैन्य प्राणदाय दशकंठ विध्वंसनाय रामेष्ठाय महाफाल्गुणसखाय सीतासहित रामवरप्रदाय षट्प्रयोगागम पंचमुखवीर हनुमान् मंत्रजपे विनियोगः ओम हरिमर्कटमर्कटाय बम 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 पौषट् स्वाहा ओम हरिमर्कटमर्कटाय फम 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 फट् स्वाहा ओम हरिमर्कटमर्कटाय खेम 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 मारणाय स्वाहा ओम हरिमर्कटमर्कटाय लुं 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 आकर्षित सकल संपत्कराय स्वाहा ओम हरिमर्कटमर्कटाय धम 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 शत्रुस्तंभनाय स्वाहा ओम टम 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 कूर्ममूर्तये पंचमुखवीर हनुमते परयंत्र परतंत्रोच्चाटनाय स्वाहा ओम कं खं गं घं ज्ञं चं छं झं झं ज्ञं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं शं सं हं लं क्षं
स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पञ्चमुखहनुमते टं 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुखहनुमते कराळवदनाय नरसिंहाय ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडाननाय पञ्चमुखहनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखाय आदिवराहाय लं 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 नृसिंहाय नीलकण्ठमूर्तये पञ्चमुखहनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये सकलप्रयोजननिर्वाहकाय स्वाहा। ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय सीताशोकनिवारणाय श्रीरामचन्द्रकृपापादुकाय महावीर्यप्रमथनाय ब्रह्माण्डनाथाय कामदाय पञ्चमुखवीरहनुमते स्वाहा। भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी ढाकिन्यन्तरिक्ष ग्रह परयन्त्र परतन्त्रोच्चाटनाय स्वाहा। सकलप्रयोजननिर्वाहकाय पञ्चमुखवीरहनुमते श्रीरामचन्द्रवरप्रसादाय जं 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 स्वाहा। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपेत् स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठेन्नित्यं सर्वसम्पत्करं शुभं चतुर्वारं पठेन्नित्यं सर्वरोगनिवारणं पञ्चवारं पठेन्नित्यं सर्वलोकवशङ्करं षड्वारं च पठेन्नित्यं सर्वदेववशङ्करं सप्तवारं पठेन्नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठेन्नित्यं इष्टकामार्थसिद्धिदं नववारं पठेन्नित्यं राजभोगमवाप्नुयात् दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठेन्नित्यं सर्वसिद्धिर्भवेद्भवम् निर्बलो रोगयुक्तश्च महाव्याध्याधिपीडितः कवचस्मरणेनैव महाबलमवाप्नुयात् इति सुदर्शनसंहितायां श्रीरामचन्द्रसीताप्रोक्तं श्रीपञ्चमुखहनुमत्कवचम्। ॐ तत्सत्। सर्वे जनाः सुखिनो भवन्तु।